स्थानि धर्माणि कृतमान्यसन्नतिरनाकमहिमानश्च त्रिभुवने साध्याः सन्ति देवाः। ये सारा लेना अब आपने अपना और चम्मच से घी भी लेना ना, पहले घी लेना, बाएं दायां ऐसे। ॐ मूर्धानां दिवोऽर्किं पृथिव्या वैश्वानरमृतम् अजातम् अग्निं कविगुं सम्राजं तिथिं जननामासन्नपात्रं जनयन्त देवाः। ॐ पूर्णा दर्भी परापत सुपूर्णा पुनरापत भस्नेव विक्रीण बहायकुमोर्जिगुं शत्क्रतो स्वाहा। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेव वशिष्यते स्वाहा। इसको घी को ना थोड़ा पिघला के गाढ़ा लगा दो। ॐ वसुपुत्रमसि शब्दारं वसुपुत्रमसि सहस्रधारं देव सपनाथ वसुपुत्र शब्दारं सुपकामदुक्षा नमो नमः। ॐ त्रायुकं चन्द्रग्नेः। दशशित्रायुकं दक्षिणबाहुकूलेः। लो और इसको आपने आगे बाद में चढ़ा दो।